आदिशक्ति नमः ओम ऐं ह्रीं श्रीं परमयोत्सवे नमः ओम ऐं ह्रीं श्रीं ओंकाराय नमः ओम ऐं ह्रीं श्रीं ह्रींकाराय नमः ओम ऐं ह्रीं श्रीं समस्तान्तरात्माय नमः ओम ऐं ह्रीं श्रीं सर्वाभरणभूषिताय नमः ओम ऐं ह्रीं श्रीं सर्वदुःखप्रवासबधाय अहं रुद्रभर्वदो विश्वराम्यहमादित्यैरत विश्वदेवैः अहं मित्रो वरुणो भाविभर्म्यहमिन्द्रास्ति अहमश्विनो भा अहं सोमामाहणसं विहर्म्यहं त्वष्टारमतभूषणं धनम् अहं दाधामिन्द्रवीणं हविष्पाते पुत्रां हेर्गमानि वसूनाञ्चिगिदिशे प्रथमादित्यानाम् तां पश्यादियत्राणि दिगयीं शृणोत्युक्थम् अमन्तभो मां तमुपक्षियं दुष्ट